कवचम् नार्गलास्तोत्रम् कीलकम् नारासकम् न सूक्तम् नापि ध्यानम् च न्यासो न च वाचनम् कुञ्जिका पाठमात्रेण दुर्गा पाठफलम् लभेत् अतिगुह्यतरम् देवी देवानामपि दुर्लभम् गोपनीयम् प्रयत्नेन स्वयोनीरिव पार्वती मारणमोहनम् वश्यम् स्तम्भनोच्चाटनादिकम् पाठमात्रेण सिद्ध्येत कुञ्जिकोस्तोत्रमुत्तमम् अथ मन्त्र ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ज्वल लं सं लं चं फट् स्वाहा नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनि नमस्ते कवहारिण्ये नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि जागृतं हि महादेवी हे कार्ये सृष्टिरूप